अथ 15. मैत्रेय उवाच अथ तस्य पुनर्विप्रैः अपुत्रस्य महीपतेः बाहुभ्याम् मथ्यमानाभ्याम् मिथुनम् समपद्यत। तद्दृष्ट्वा मिथुनम् जातम् ऋषयो ब्रह्मवादिनः ऊचुः परमसन्तुष्टा विदित्वा भगवत्कलाम्। ऋषय ऊचुः एष विष्णोर्भगवतः कला भुवनपालिनी इयम् च लक्ष्म्याः सम्भूतिः पुरुषस्यानपायिनी। अयम् तु प्रथमो राज्ञाम् पुमान् प्रथयिता यशः पृथुर्नाम महाराजो भविष्यति पृथुश्रवाः। इयम् च सुदती देवी गुणभूषणभूषणा अर्चिर्नाम वरारोहा पृथुम् एवावरुन्धती। एष साक्षात् हरेरंशो जातो लोकरिरक्षयाम्। इयम् च तत्परा हि श्रीः अनुजज्ञे अनपायिनी। मैत्रेयो उवाच प्रशंसन्ति स्म तम् विप्रा गन्धर्वप्रवरा जगुः मुमुचुः सुमनोधाराः सिद्धा नृत्यन्ति स्वस्त्रियः। शङ्खतूर्यमृदङ्गाद्या नेदुर्दुन्दुभयो दिवि तत्र सर्व उपाजग्मुः ते वर्षि पितॄणाम् गणाः। ब्रह्मा जगद्गुरुर्देवैः सहासृत्य सुरेश्वरैः वैन्यस्य दक्षिणे हस्ते दृष्ट्वा चिह्नम् गदाभृतः पादयोररविन्दम् च तम् वै मेने हरेः कलाम्। यस्या प्रतिहतम् चक्रम् अंशः स परमेष्टिनः तस्याभिषेक आरब्धो ब्राह्मणैः ब्रह्मवादिभिः। आभिषेचनिकान् यस्मै आजह्रुः सर्वतो जनाः सरित्समुद्रा गिरयो नागा गावः खगामृगाः। द्यौः क्षितिः सर्वभूतानि समाजह्रुरुपायनम् सोऽभिषिक्तो महाराजः सुवासाः साध्वलङ्कृतः पत्न्यार्चिषालङ्कृतया विरेजे अग्निरिवापरः। तस्मै जहारधनदो हैमम् वीरवरासनम् वरुणः सलिलस्लावम् आतपत्रम् शशिप्रभम् वायुश्च वालव्यजने धर्मः कीर्तिमयीम् स्रजम्। इन्द्रः किरीटम् उत्कृष्टम् दण्डम् संयमनम् यमः। ब्रह्मा ब्रह्ममयम् वर्म भारती हारमुत्तमम्। हरिः सुदर्शनम् चक्रम् तत्पत्न्यव्याहताम् श्रियम्। दशचन्द्रमसिम् रुद्रः शतचन्द्रम् तताम्बिकाम्। सोमो अमृतमयानश्वान् त्वष्टारूपाश्रयम् रथम्। अग्निराजगवम् चापम् सूर्यो रश्मिमयानिशून्। भूः पादुके योगमय्यौ द्यौः पुष्पावलिम् अन्वहम्। नाट्यम् सुगीतम् वादित्रम् अन्तर्धानम् च केचराः। ऋषयश्चाशिषः सत्याः समुद्रः शङ्खमात्मजम्। सिन्धवः पर्वता नद्यो रथवीथीर्महात्मनः। सूतोऽथ मागधो वन्दी तम् स्तोतुम् उपतस्थिरे। स्थावकांस्तान् अभिप्रेत्य पृथुर्वैन्यः प्रतापवान्। मेघनिर्घ्रादया वाचा प्रहसन् इदमब्रवीत्। पृथुरुवाच भोः सूत हे मागध सौम्यवन्दिन्। लोकेऽधुना स्पष्टगुणस्य मे स्यात्। किमाश्रयो मेस्तव एष योज्यताम्। मामय्यभूवन् वितथा गिरोवः। तस्मात्परोक्षे स्मदुपश्रुतान्यलम् करिष्यतस्तोत्रमपीच्य वाचः। सत्युत्तमश्लोकगुणानुवादे जुगुप्सितम् न स्तवयन्ति सव्याः। महद्गुणानात्मनि कर्तुमीशः कस्तावकैः स्थावयते सतोऽपि। ते स्या भविष्यन् इति विप्रलब्धो जनावहासम्
कुमतिर्न वेद प्रभवो ह्यात्मनस्तोत्रम् जुगुप्सन्त्यपि विश्रुताः ह्रीमन्तः परमोदाराः पौरुषं वा विगर्हितं वयं तु अविदिता लोके सूताद्यापि वरीमभिः कर्मभिः कथमात्मानं गापयिष्याम बालवत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पञ्चदशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय। अथ पञ्चदशोऽध्यायः। मैत्रेय उवाच अथ तस्य पुनर्विप्रैः अपुत्रस्य महीपतेः बाहुभ्यां मध्यमानाभ्यां मिथुनं समपद्यत। तद्दृष्ट्वा मिथुनं जातं ऋषयो ब्रह्मवादिनः ऊचुः परमसन्तुष्टा विदित्वा भगवत्कलां। ऋषय ऊचुः एष विष्णोर्भगवतः कलाभुवनपालिनी इयं च लक्ष्म्याः सम्भूतिः पुरुषस्यानपायिनी। अयं तु प्रथमो राज्ञां पुमान् प्रथयिता यशः पृथुर्नाम महाराजो भविष्यति पृथुश्रवाः। इयं च सुदती देवी गुणभूषणभूषणा अर्चिर्नाम वरारोहा पृथुम् एवावरुन्धती। एष साक्षात् हरेरंशो जातो लोकरिरक्षयाम्। इयं च तत्परा हि श्रीः अनुजज्ञे अनपायिनी। मैत्रेय उवाच प्रशंसन्ति स्म तं विप्रा गन्धर्वप्रवरा जगुः मुमुचुः सुमनोधाराः सिद्धा नृत्यन्ति स्वस्त्रियः। शङ्खतूर्यमृदङ्गाद्या नेदुर्दुन्दुभयो दिवि तत्र सर्व उपाजग्मुः ते वर्षि पितॄणां गणाः। ब्रह्मा जगद्गुरुर्देवैः सहासृत्य सुरेश्वरैः वैन्यस्य दक्षिणे हस्ते दृष्ट्वा चिह्नं गदाभृतः पादयोररविन्दं च तं वै मेने हरेः कलां। यस्या प्रतिहतं चक्रम् अंशः स परमेष्टिनः तस्याभिषेक आरब्धो ब्राह्मणैः ब्रह्मवादिभिः। आभिषेचनिकान् यस्मै आजह्रुः सर्वतो जनाः। सरित्समुद्रागिरयो नागा गावः खगामृगाः द्यौः क्षितिः सर्वभूतानि समाजह्रुरुपायनम्। सोऽभिषिक्तो महाराजः सुवासाः साध्वलङ्कृतः पत्न्यार्चिषालङ्कृतया विरेजे अग्निरिवापरः। तस्मै जहारधनदो हैमं वीरवरासनं वरुणः सलिलस्रावम् आतपत्रं शशिप्रभं। वायुश्च वालव्यजने धर्मः कीर्तिमयीं स्रजम्। इन्द्रः किरीटम् उत्कृष्टं दण्डं संयमनं यमः। ब्रह्मा ब्रह्ममयं वर्म भारती हारमुत्तमम्। हरिः सुदर्शनं चक्रं तत्पत्न्यव्याहतां श्रियम्। दशचन्द्रमसिं रुद्रः शतचन्द्रं तताम्बिका। सोमो अमृतमयानश्वान् त्वष्टारूपाश्रयं रथम्। अग्निराजगवं चापं सूर्यो रश्मिमयानिशून्। भूः पादुके योगमय्यौ द्यौः पुष्पावलिम् अन्वहम्। नाट्यं सुगीतं वादित्रम् अन्तर्धानं च केचराः। ऋषयश्चाशिषः सत्याः समुद्रः शङ्खमात्मजम्। सिन्धवः पर्वता नद्यो रथवीथीर्महात्मनः। सूतोऽथ मागधो वन्दी तं स्तोतुम् उपतस्थिरे। स्थावकांस्तान् अभिप्रेत्य
पृथुर्वैन्यः प्रतापवान् मेघनिर्घ्रादया वाचाम् प्रहसन् इदमब्रवीत्। पृथुरुवाच भोः सूत हेमागद सौम्यवन्दिन् लोकेऽधुना स्पष्टगुणस्य मे स्यात्। किमाश्रयो मेस्तव एष योज्यताम् मामय्यभूवन् वितथा गिरोवः। तस्मात्परोक्षे स्मदुपश्रुतान्यलम् करिष्यतस्तोत्रमपीच्य वाचः। सत्युत्तमश्लोकगुणानुवादे जुगुप्सितम् न स्तवयन्ति सव्याः। महद्गुणानात्मनि कर्तुमीशः कस्तावकैः स्थावयते सतोऽपि। ते स्या भविष्यन् इति विप्रलब्धो जनावहासम् कुमतिर्न वेद। प्रभवो ह्यात्मनस्तोत्रम् जुगुप्सन्त्यपि विश्रुताः। ह्रीमन्तः परमोदाराः पौरुषम् वा विगर्हितम् वयम् तु अविदिता लोके सूताद्यापि वरीमभिः कर्मभिः कथमात्मानम् गापयिष्याम बालवत्। इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् चतुर्थस्कन्धे पञ्चदशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणम् गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।